महोदय प्रेरणा भगिनी किञ्चित् प्रेरणार्थं भाषणं कर्तुम् आगच्छति। नमो नमः। अस्मिन् सभाङ्गणे उपविष्टेभ्यः सर्वेभ्यः मम नमस्कारान् समर्पयामि। मञ्चे उपविष्टेभ्यः मुख्य अतिथिभ्यः अपि नमस्कारान् व्याहरामि। अत्र किञ्चित् अहं भारतप्रवासे अस्मि, किञ्चित् वदतु इति अत्रत्य कार्यकर्तारः उक्तवन्तः, अतः किञ्चित् वक्तुम् उत्सहे। अहम् अमेरिकादेशे वसामि, किन्तु तत्र एव मम संस्कृत अध्ययनम् अभवत्। पूर्वं संस्कृतज्ञानं न आसीत् मम। 9 वर्षेभ्यः पूर्वं मम संस्कृत अध्ययनम् आरब्धम्। तत्र अमेरिकादेशे विदेशे च अत्रापि प्रायः प्रश्नः उदेति, किमर्थं संस्कृतम् इति। किमर्थं संस्कृतं, वै संस्कृतम् इति महोदयेन उक्तं, मुरळीमहोदयेन उक्तं, तद् शास्त्रज्ञानार्थं संस्कृतम् इति। बहु सत्यविचारः, सत्यम् उक्तं महोदयेन। संस्कृतम् इति भाषा न, संस्कृतम् इति अस्माकं DNA मध्ये अस्ति। किमर्थम् इत्युक्ते अस्माकं भाषा, यथा केचन उक्तवन्तः, मम मातृभाषा तमिळ्, मम मातृभाषा कन्नडं, मम मातृभाषा मराठी इति केचन जनाः उक्तवन्तः। किन्तु अस्माकं सर्वेषां मातृभाषा का? संस्कृतं खलु। कथं? संस्कृतम् अस्माकं मातामही भाषा अस्ति। मातायाः मातुः मातामही, सा तस्याः भाषायाः केचन शब्दान् वयं स्वीकृत्य अस्माकं मातृभाषासु सम्मिलिताः सन्ति। अतः वयं सर्वे पूर्वे अस्माकं DNA मध्ये अस्ति संस्कृतम्। अतः सुलभमेव, नैव क्लिष्टा न च कठिना, कष्टं नास्ति एव। किञ्चित् प्रयत्नं करणीयं तावदेव, किञ्चित् अप्लिकेशन् करणीयं तावदेव। तद् कथं करणीयं, किमर्थं करणीयम् इत्युक्ते, अस्माकं संस्कृतं यत् अस्ति तद् अस्माकं, यथा महोदयेन उक्तं, कलाचारं, संस्कृतिः, अस्माकं संस्कृतिः, भारतीयसंस्कृतिः, पुराणानि, इतिहासाः सर्वे संस्कृते एव सन्ति खलु। संस्कृते एव लिखितम् अस्ति सर्वं। तर्हि तद् कथं वयं அவகச்சாமः, how do we understand, எப்படி கற்றுக்கிறது, எப்படி அதை புரிஞ்சுக்கிறது? எப்போதுமே டிரான்ஸ்லேஷன்லேயே கற்றுக்க முடியாதுன்னு, எப்படி அதை கற்றுக்கணும் அப்படின்னா, संस्कृतेन संस्कृतं, संस्कृतम् उपयुज्य संस्कृतं पठतु, संस्कृतम् उपयुज्य संस्कृतम् अवगच्छतु। कठिनं नास्ति। किञ्चित् अभ्यासं कृत्वा, किञ्चित् अध्ययनं कृत्वा, अडिमेल अडि वच्चु நிச்சயமா கற்றுக்கலாம். ரொம்ப அதுக்கு நானே ஒரு எக்ஸாம்பிள். पूर्वं संस्कृत ज्ञानं नासीत् मम, श्लोकज्ञानम् आसीत्। बाल्यकालात् आरभ्य श्लोकान् पठितवती, तत्सर्वं उपन्यासान् श्रुतवती, किन्तु किञ्चित् कनेक्षन् कृत्वा पूर्वं मम अवगमनम् आसीत्। अधुना कथं प्रचलति? ज्ञानम् अध्ययनं कृत्वा किञ्चित् ज्ञान अभिवर्धनं भवति। कथम्? अभ्यासं करणीयं, पठनं करणीयं। पठनं केवलं पठनं न, पठनं पर्याप्तं नास्ति। किमर्थम् इत्युक्ते, यदा वयं पठामः पर्याप्तम्, अहं कोविदपर्यन्तं पठितवती, पर्याप्तं।
इतोपि न अध्ययनं कर्तुं किमपि नास्ति, किन्तु यदा वयम् अन्यान् पाठयामः तदा एव अस्माकं ज्ञानस्य वर्धनं भवति। कथं तद् कथम् इत्युक्ते वयं यदा पाठयामः तदा छात्राः अस्मान् प्रश्नं पृच्छन्ति, इदु पुरीलिये, इदु एप्पडी, तदा वयमपि गत्वा पुनः रेफर् कुर्मः। डिक्षनरी एडुत्तु இந்த पुस्तकत्ल पार्त्तु वयं किञ्चित् रीइवाल्युयेट् रीफर्बिश् सर्वं कुर्मः। तदनन्तरम् अस्माकं ज्ञानमपि वर्धते। तस्मात् अतः इतोपि एकं कारणम् अस्ति संस्कृत अध्ययनस्य। किम् इत्युक्ते केवलम् अस्माकं कृते न, अस्माकं पियर्स् कृते न, अस्माकं बालाः बहु मुख्याः। अस्माकं बालाः दे आर् द बीकन् लैट्स् आफ् अवर् नेक्स्ट् जनरेशन्। वयं न पाठयामश्चेत् ते कथं वा जानीयुः संस्कृतं नाम किं, संस्कृतिः नाम किं, द्वयोः मध्ये कः सम्बन्धः, कथं तस्य वर्धनं करणीयम्। अग्रे गत्वा ते एव तद् टार्च् स्वीकुर्वन्ति खलु, ओलिम्पिक् टार्च् इव वयं दद्मः, ते स्वीकुर्मः, ते तेषां बालान् तद् अनन्तरं दद्युः। अतः तद् कथम् इत्युक्ते वै, अगेन् द क्वशन् इस् why do we do that? Because for the children it is an easy analogy that I would like to give. One is giving them home cooked food. बहु सम्यक् अस्ति, पक्व अन्नं ददातु, अस्माकं शास्त्रमस्ति, सर्वं पाठयतु, मेमरैस् एव्रिथिङ्ग्, सर्वम् अवगतं, किन्तु तावदेव, that their knowledge ends there. किन्तु यदि वयं पाकशास्त्रमेव दद्मः, if we give them the art of cooking, then that will take them a long way. Using that knowledge, they will be able to not just learn the shastrani, they will be able to learn everything else. They will be able to explore. You're giving them the tools. अतः अमेरिकादेशे वयं संस्कृतगृहनिर्माणम् इति वयं बहु मुख्य अवधानं दद्मः। तत्र संस्कृतगृहनिर्माणं बहु मुख्यम् अस्ति। तत्र बालानपि पाठयामः, बालकेन्द्रम् इति वर्गान् पाठयामः, अत्रापि प्रचलेत्, किन्तु तत्र बहु अवधानं दद्मः। किमर्थम् इत्युक्ते वी वाण्ट् दि फ्यूचर् जनरेशन् आल्सो टु लर्न् इट्। अतः अस्माकं तत्र अस्मिन् वर्षस्य शिबिरगीतमस्ति, संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्, संस्कृताय अर्पणम् इति। संस्कृताय अर्पणं, संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम्। अन्तिमं चरणं तत्र भवति, संस्कृतेन चिन्तनं मानसोल्लासनं, संस्कृतेन भाषणं संस्कृतेन लेखनं सर्वकार्यसाधनं, संस्कृतेन भाषणं भरतवर्षभूषणं, संस्कृतेन पाठनं संस्कृताय जीवनं, संस्कृतेन पाठनं संस्कृताय अर्पणम् इति गीतम् अस्ति। अतः अहं सर्वान् निवेदयामि, कृपया संस्कृतं पठन्तु, पाठयन्तु, प्रचारं कुर्वन्तु, अन्यानपि प्रेरयन्तु इति अहं सविनयं प्रार्थयामि। विरमामि च। धन्यास्मि।